अस्तु तत्र सुशीलाक्क भवती वदति वा वक्रतुण्डमहाकाय? अञ्जनानन्दनं वीरं जानकी शोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम्। अस्तु इष्टदेवता प्रार्थनां कृतवती तदपि सम्यक् एव। तर्हि अहमेव वक्रतुण्ड इति वदामि। वक्रतुण्डमहाकाय सूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकारेषु सर्वदा। सरयु तत्र पठामि संस्कृतं, भवती वदतु, भवत्याः पिता अनुवदति। पादशः। पठामि संस्कृतं नित्यं पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। सम्यक्। तर्हि तत्र एकादशी अद्य वा अथवा ह्यः आसीत् वा? अद्य एकादशी अद्य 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 ओ अस्तु, अस्माकम् अभवत्, ह्यः आसीत्। इत्युक्ते शनिवासरे इदानीं द्वादशी अपि। सम्यक्। तर्हि तत्र किम् एकादशी निमित्तं भवन्तः किं कुर्वन्ति? उपवासं कुर्वन्ति। उपवास उपमा उपवासः। अस्तु सम्यक्। सर्वे उपवासं कुर्वन्ति वा कथं? तथा। ममापि किं भवति, यदा प्रवासे भवामि मम तु कष्ट इत्युक्ते तत्र एकं तु एवम् अस्ति तत्र यथा भवन्तः व्रतरूपेण एकादशी व्रतं कुर्वन्ति तथा मम नास्ति। यथा श्रीवत्सः सूचितवान् एवमिति, तथा भवति मम अपि। रम्या कंप्लीट एकादशी करती है। का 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 करोति का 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 रम्या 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 कंप्लीट एकादशी। तत्र अहमपि कदाचित् करोमि। तत्र मम तु यदा प्रवासः भवति, मम कारणं किं भवति इत्युक्ते, यदा प्रवासे भवामि गृहाणि गच्छामि किल सम्पर्कार्थं, तत्र अहं किमपि न खादामि एकादशी, ते खिन्नाः भवन्ति तत्र। ते इत्युक्ते वस्तु फलं खादति वा, तत् खादति वा, साबुदाना खादति वा इत्यादिकं। किमर्थमित्युक्ते तत्र सर्वेषां तु तत्र एकादशी इत्युक्ते भिन्नप्रकारेण अर्थः भवति तेषां। सो तर्हि न तद् न खादामि एतद् न खादामि इति वदामि, तर्हि अनन्तरं तत्र मम सम्पर्कः इत्युक्ते तत्र गत्वा संस्कृतविषये, संस्कृतभारतीविषये कथं ते उदाहरणं संस्कृतं पठेयुः अथवा संस्कृतं कार्यं कुर्युः इत्यादिकं सम्भाषणं करणीयं किल, तद् मुख्यं। नो चेत् तत्र मम भोजनविषये एव तत्र भवति। तदर्थमेव अहं तत्र तेषु विषयेषु किमपि न वदामि यदा सम्पर्के भवामि। गृहे भवामि तदा मम पत्नी स्मारयति, एकादशी कदा इति पृच्छति मा। किमर्थमित्युक्ते वन्स् इन् 2 वीक्स् भागच्छति किल, पूर्वं सा जानाति कदा इति पृच्छति। इत्युक्ते सापि न करोति, परन्तु तद्दिने किञ्चित् सर्वं न्यूनं भवति गृहे। अस्तु तर्हि सरयू एकादशी इच्छति। करोमि करोमि किमर्थम् इति करोमि करोमि डिफरेंट खाद्यानि खादितुं शक्यते। रूटीन् खाद्यं नास्ति किल। ओन्ली उप्पिट्टु ओन् एकादशी। भवती उप्पिट्टु इच्छति वा? अहम् अवलक्की अहम् उत्तमरीत्या उप्पिट्टु करोमि, जानाति वा? यदा भवत्याः गृहम् आगच्छामि सूचयतु, भवती अहं च मिलित्वा उप्पिट्टु पचामः। वदति किम्?
न न न, अहं किम् उक्तवान्? भवती अहं च इति अहं च Maintain it good job. अहं किम् उक्तवान्? खादामः इति न उक्तवान्, पचामः इति उक्तवान्। पचामः अहम् इन्ग्रेडियेण्ट्स् न जानामि। चिन्ता मास्तु, तदेव अहं पाठयामि भवतीं, संस्कृतेन पाठयामि। उपमा कथं तत्र करणीयं पक्तव्यं इति। पक्तव्यं पक्तव्यं पचनीयं स्यात् प्रायः। पचनीयं सत्यं सत्यम् उत अस्तु तर्हि तत्र अग्रे सरामः। अद्य यथा अहम् उक्तवान् तावान् समयः नास्ति, वयम् एकं श्लोकं पठामः, तत् पठित्वा अग्रे गच्छामः। तत्र श्लोकं तु वयं जानीमः, सामान्यः श्लोकः, सर्वदा वदामः। तो न जानामि एतं श्लोकं पूर्वं वयं पठितवन्तः वा न वा इति। तत्र सो तत्र पुनः तत्र पक्तव्यमेव सम्यक्, पचनीयम् इति नास्ति, पक्तव्यमेव सम्यक्। अस्तु, तो तर्हि पत्रं प्राप्तवन्तः, लेखनी प्राप्ता? अस्तु, श्लोकः तु सामान्यः। श्रीहर्ष, भवान् जानाति वा? आकाशात् पतत् आकाशात् पतितं तोयं यथा गच्छति सागरं सर्वदेव नमस्कारः। लिखन्तु तद् तं श्लोकं स्मरणबलात् लिखन्तु, अस्तु वा? कुत्रापि मा पश्यन्तु, लिखन्तु। ಒಂದೇ 5 ನಿಮಿಷದ ಪಾಠ ಬೇಕು ರೀ. ಬಾರಿ ಫಾಸ್ಟ್. ಆಕಾಶ ಇದು ಕೇಳ್ಸುತ್ತಜ್ಜಿ. ಆಕಾಶ ಬಯಲು ನನಗೆ ಬೀಟ್ ಹಾಕಲ್ಲ, ಅದಕ್ಕೆ ಬೇಗ पुनः वदतु सरयू। आकाशात् पतितं तोयं यथा गच्छति सागरं सर्वदेव नमस्कारः केशवं प्रति गच्छति। अस्तु, लिखन्तु। सर्वदेवनं नमस्कारः। सर्वदेव नमस्कारः। सर्वदेव नमस्कारः केशवं प्रति गच्छति। आकाशात् पतितं तोयं लिखितवन्तः? पुनः वदामि। आकाशात् पतितं तोयं यथा गच्छति सागरं सर्वदेव नमस्कारः केशवं प्रति गच्छति इति। प्रति गच्छति यति गच्छति सागरं, सागरं यति गच्छति इति गच्छति न, यथा गच्छति सागरं, यथा गच्छति सागरं, गच्छति सागरं। पुनः आकाशात् पतितं तोयं यथा गच्छति सागरं सर्वदेव नमस्कारः केशवं प्रति गच्छति इति श्लोकः। अस्तु वा? अद्य तु एकादशी अस्ति, केशवस्य स्मरणम् उत्तमं भवति। तर्हि लिखितवन्तः वा? आम्, नमस्कार लिखितवन्तः? आं न? अस्तु अस्तु, तर्हि दर्शयामि। तत्र पश्यन्तु। दृष्ट्वा भवन्तः
द्रष्टुं शक्नुवन्ति? केशवं प्रति केशवं प्रति गच्छति पतितं तोयम् आकाशात् आकाशात् पतितं तोयं यथा गच्छति सागरं सर्वदेव नमस्कारः केशवं गच्छ। अस्तु आम् अत्र पश्यतु। प्रति गच्छति एकमेव शब्दं किल? तत् चिन्तयामः तत्र किम् अहमपि न जानामि इदानीं। भवन्तः मौल्याङ्कनं कृतवन्तः वा? इदानीं यथा श्लोके अस्ति तथा कुर्वन्तु। मौल्याङ्कनं लिखितवन्तः किल? कस्य कृते 0 अभवत्? कोऽपि दोषः नास्ति। अस्तु एकक्षणं रम्या वदति दोषः नास्ति इति। अस्तु अन्य कोऽपि अस्ति वा दोषः नास्ति इति? भवान् अपि वा? दोषः नास्ति। ओ अस्तु सुशीलका भवत्याः अपि नास्ति। वाव् हर्ष 3 आकाशात् दोषत्रयम् आकाशात्। सरयो भवत्याः कुत्र? आकाशात् पतितं तोयं कुत्र? आकाशपर्यन्तमिति एवम् अस्ति, परन्तु कस्मिन् अक्षरे? कंटिन्यूएशन बर्दियाळ समस्तपद आकाशात् पतितं तोयम् इति चिन्ता नास्ति। आकाशात् पतितम् इति यदि योजयति चिन्ता नास्ति। किमर्थमित्युक्ते तत्र तु पदद्वयमित्येव चिन्तयामः, चिन्ता नास्ति। यदि योजयति दोषः नास्ति, परन्तु आकाशात् पतितम् अनन्तरं तोयमिति तत्र न योजयतु। तदपि योजितवती वा? आमाम् ओ भवती पदत्रयमपि योजितवती। तद् न भवति। किमर्थम्? इदानीं पतितम् इति अस्ति, अन्ते किमस्ति? तोयम् अनुस्वारः अस्ति। पतितं पतितं तत्र किम् अस्ति? अनुस्वारः किल? तोयं प्रथमम् अक्षरं किम्? तकारः। अहं किम् उक्तवान्? यदा कदापि किमपि अक्षरं वक्तुम् इच्छामः वयं तत्र कारः इति योजयामः। कार उप्पिट्टु कार इति आक्चुअली ಅಲ್ಲಿ ಖಾರ ಖ ಇತಿ ಮಹಾಪ್ರಾಣ ನಾವು ಹೇಳಬೇಕಾಗಿರೋದು, ಬಟ್ ನಾವು ಯಾರು ಹೇಳಲ್ಲ, ಕಾರ ಕಾರ ಅಂತೀವಿ. ಸೊ किमर्थं कार तदर्थं कार बट एक्चुअली खार इति कन्नड भाषायां महाप्राण ख इति भवति। भवतु नाम सः भिन्नः विषयः। अत्र तु अल्पप्राणः ककारः। सो क इति ककारः इति वदामः। ता भवति तकारः, हा भवति हकारः, गा भवति गकारः, ई भवति इकारः, ओम ओंकारः। अवगतं? तो तदक्षरं वक्तुं तदनन्तरं कारः इति योजयामः। तेन किं भवति? किमर्थमित्युक्ते ता इति न वदामः। ता इत्युक्ते तत्र एकम् अक्षरं नास्ति। तत्र त इति एकः अक्षर, एकम् अक्षरम्, अ इति द्वितीयम् अक्षरम् अस्ति। तदर्थमेव ता इति न वदामः। किं वदामः? तकारः। तकारः इत्युक्ते त एव भवति, तत् आ न भवति इति अर्थः। अवगतं? सो भवती संस्कृतेन यदा अक्षराणि पृथक् पृथक् वक्तुम् इच्छति कारः इति योजयतु। अस्तु वा? अस्तु। पतितम् इति तत्र अनुस्वारः, तोयं तत्र तकारः अस्ति। तत्र किं भवति? यदि योजयति तत्र योजयित्वा वदतु, उच्चारणं करोतु। आकाशात् आकाशात् मास्तु, पतितं तोयं योजयतु, वदतु। पतितं तोयं। शीघ्रं पतितं तोयं ಹೇಳ್ತಾ ಹೋಗೋ, ವಿತೌಟ್ ಎನಿ ಪಾಸ್. पतितं तोयं, पतितं तोयं। पतितं तोयं, पतितं तोयं। अनुस्वारः किं भवति? नकारः भवति। किमर्थं? त थ द ध न अन्तिम अक्षरं न अस्ति। यथा गोविन्दः, गोविं द इति अस्ति, परन्तु यदा वयं तत्र अनुस्वारसहितं तत्र वदामः, अनुस्वारस्थाने नकारः आगच्छति। गोविन्दः इति भवति। अस्तु वा? तथैव पतितं तोयम् इति भवति यदि योजयति।
तो योजयतु परन्तु तत्र सन्धिः भवति तदा परन्तु आकाशात् पतितम् इत्यदस्ति तत्र तु चिन्ता नास्ति आकाशात् इत्येव पदं पतितम् इति पकारः एव तत्र योजयति तत्र सन्धिः अपि न भवति केवलं योजयति इति भवति तत्र दोषः नास्ति परन्तु पतितं तोयमिति योजयति तत्र योजनसमये अनुस्वारः गच्छति नकारः आगच्छति पतितं तोयमिति तद् तद् नास्ति चेत् -1 पायिण्ट् अस्तु वा अवगतम् आम् अस्तु सम्यक् इदानीम् अक्षराणि कानि इति वदामः सारी अक्षराणि पदानि हर्ष पदानि एकमेकं पदं वदतु आकाश आकाशात् आकाशात् अस्तु रम्या पतितं सरयु तोयं सुशीलक यथा यथा था महाप्राण यथा तोयम् इति अपि विसर्ग तु अयं पतितं पदं पदमेव तोयमिति पदं हे भोः किम् एतद् जलं तोयं तीर्थः तीर्थम् इत्यादिकं जलस्य पदानि अन्यपदानि सरयु न श्रीवत्स गच्छति यथा गच्छति यथा गच्छति अस्तु रम्या पुनः सागरं सागरम् अस्तु श्रीहर्ष सर्वे सर्वदेव सर्वदेव नमस्कारः एकमेव पदम् अहं दर्शितवान् भवान् दृष्टवान् वा you got more mistakes तत्र तर्हि नमस्कारः एकमेव पदम् अस्तु वा अपरमपि अस्ति हे and also सागरम् अन्ते किम् अस्ति मकारः अस्ति अनुस्वारः अस्ति मकारः अस्ति सम्यक् अस्ति यदि अनुस्वारः दोषः तत्र किमस्ति वाक्यस्य अन्ते मकारः लेखनीयः इति नियमः अस्तु वा सर्वनेम नमस्कारः एकमेव पदं सरयु केशवम् अक्का प्रतिगच्छति प्रति प्रतीति एकं पदं गच्छति इति द्वितीयं पदं प्रतिगच्छति पदति -1 लिखतु -0.1 प्रतीति भिन्नं गच्छति इति भिन्नं किमर्थं तद् वदामः प्रथमं तदेव वदामः अनन्तरं श्लोकस्य अर्थम् अवगच्छामः तत्र संस्कृतव्याकरणे केचन शब्दाः सन्ति ते शब्दाः यदा धातुः भवति ते शब्दाः धातुः अस्ति धातुः इत्युक्ते क्रियापदं क्रियापदस्य मूलं धातु इति वदामः उदाहरणं गच्छति इति क्रियापदं गम् इति धातुः पठति इति क्रियापदं पठ इति मूलधातुः इत्युक्ते धातुः इत्युक्ते ततः अन्यत् किमपि आगच्छति इति भवति इति अर्थः धातोः पूर्वं प्रिफिक्स् रूपेण पूर्वं यदि एते शब्दाः आगच्छन्ति केचन शब्दाः के शब्दाः तेषां कृते प्रादयः इति वदामः शिवत्स लिखितवान् वा रम्या लिखितवती प्रादयः इति एकं पदं तत्र प्रादयः इत्युक्ते तत्र प्र इति एकः शब्दः तथा आदयः प्रादयः इत्युक्ते काचित् आवलिः इत्युक्ते शब्दानाम् आवलिः लिस्ट् आफ् वर्ड्स् तत्र शब्दाः तत्र प्र इति आदौ अस्ति इति तद् प्रादयः इत्युक्ते उदाहरणमत्र भवन्तः सर्वे पठन्ति कोऽपि मां पृच्छति अद्य वर्गं के आगतवन्तः अहं न जानामि के आगतवन्तः इत्युक्ते कदाचित् नामानि न स्मरामि तदा अहं किं वदामि श्रीवत्सादयः वर्गम् आगतवन्तः इत्युक्ते किं श्रीवत्सः अपि आगतवान् अन्ये अपि आगतवन्तः
तत्र यदि आवलिं वयं कुर्मः श्रीवत्सः, रम्या, सरयूः, सुशीला, श्रीहर्षः, तत्र पञ्चजनाः सन्ति। तान् वक्तुं किं वदामः? तत्र श्रीवत्सादयः इति वदामः। अथवा कदाचित् वयं पुराणे शृणुमः इन्द्रादयः इत्युक्ते किम्? इन्द्र प्लस् इन्द्रः, आदय वरुणः, वायुः, अग्निः, अन्यदेवाः इति अर्थः। वर्ग देवगण देवगण न, अन्यदेवाः इति देवगणः भवितुमर्हति, अन्यदेवाः इति अर्थः। इन्द्रः अन्ये च इति अर्थः, अन्यदेवाः इति अर्थः। ते ब्रह्मलोकं गच्छन्ति, तेषां कृते अन्यत् किमपि नास्ति। यत्किमपि तत्र लघु शिशुः इव यदा कदापि कोऽपि तत्र आपत्तिः आगच्छति तदा इन्द्रादयः रन् टु द पेरेण्ट्, ब्रह्माणं प्रति गच्छन्ति। तथा इन्द्रादयः, तथैव प्रादयः इति शब्दः। तत्र 22 शब्दाः सन्ति। कति सन्ति? 22। उप, उत्, अप, परि इत्यादयः शब्दाः। यूजुअली 1 or 2 syllables भवति। वि, आ इत्यादिकम् इति सर्वं भवति। 22 सन्ति। तत्र प्रा इति आरम्भे अस्ति, तदर्थमेव प्रादयः इति वदामः। अस्तु वा? प्रादयः। प्रादः इत्युक्ते बहुवचने, यथा हरिः, हरयः, तत्र बहुवचने हरयः इति भवति। तो प्रादिः इति एकवचने, प्रादयः इति बहुवचने। 22 किल, तदर्थं तो प्रादयः इति वदामः। सो एते शब्दाः धातुः अस्ति किल, तत् पूर्वम् आगच्छति, तेन उपसर्गः इति भवति तस्य नाम। तेषां शब्दानां नाम किं भवति? उपसर्गः इति वदामः। ओन्ली व्हेन दे आर they come along with a dhatu. If not, they are not upasarga. Pradaya eva. तथा। अस्तु वा? उदाहरणं सरयो, यदा भवत्याः शालायाः नाम किम्? सिन्धी हैस्कूल्। सिन्धी हैस्कूल्। सिन्धी हैस्कूल् तत्र यूनिफार्म् अस्ति किल, तदा यदा धरति तदा अन्ये चिन्तयन्ति एषा सिन्धी हैस्कूल् छात्रा इति। एवमेव अन्यत् किमपि चूडिदार् इत्यादिकं धरति तर्हि न जानन्ति एषा सिन्धी स्कूल् इति। तो तदा काचित् बालिका यदा सिन्धी स्कूल् यदा धरति तदा सिन्धी स्कूल् छात्रा इति जानन्ति। तथा प्रादयः यदा धातुना सह भवन्ति तदा उपसर्गः इति तेषां नाम। अस्तु वा? भवतु नाम तदर्थमेव तत्र। परन्तु एते प्रादयः दे कैन बी ऐदर विथ धातु ऑन देयर ओन अपि। अत्र ऑन इट्स ओन अस्ति प्रति इति प्रादिषु एकः शब्दः, परन्तु उपसर्गः नास्ति। किमर्थं? प्रति गच्छति इत्युक्ते किं? प्रति गच्छति इत्युक्ते गोविन्दः भारतम् आगच्छति, हर्षस्य गृहम् आगच्छति जुलै 11th, रैट् हर्ष? आम् आम् ओके। तत्र भारतम् आगच्छति, अनन्तरं भारतात् सः प्रतिगच्छति। प्रतिगच्छति इत्युक्ते आगतवान्, प्रतिगतवान् इति वापस् इति अर्थः। यदा प्रति इति भवति तत्र प्रतिगच्छति इति अर्थः। परन्तु प्रति इति भवति सपरेट्लि, तत्र किमस्ति? केशवं प्रति, औन् टुवर्ड्स् इति अर्थः। केशवन कडेगे इति अर्थः। केवलं केशवं प्रति गच्छति इत्युक्ते इट् केम् फ्रम् केशव इति अर्थः आगते अलिगे। केशवं प्रति गच्छति, प्रतिगच्छति इति एकमेव पदं भवति। अर्थः किं भवति? केशवस्य समीपे तत् जलम् आसीत्, इदानीम् नमस्कारः, क्षम्यतां, सः नमस्कारः केशवस्य समीपे आसीत्, पुनः तत्रैव गच्छति इति अर्थः। परन्तु तथा नास्ति। नमस्कारः कुत्र अस्ति? अत्र अस्ति, भक्तस्य समीपे अस्ति। तद् केशवं प्रति गच्छति। तत्र तु प्रति इति सपरेट् भवति। तत्र अवगच्छन्ति वा?
प्रति गच्छति इत्युक्ते ततः आगतं पुनः गतम् इति अर्थः। प्रति गच्छति इत्युक्ते अन्यत् किमपि अस्ति, तत् तं प्रति, तत् प्रति, तां प्रति गच्छति इति। अस्तु वा? सो श्लोकेषु कदाचित् यदा भवन्तः पठन्ति अवधानं ददतु। अस्तु वा? अवधानं दत्वा श्लोकः वक्तव्यः कदाचित्। अस्तु, पुनः तत्र किम् अस्ति? आकाशात् पतितं तोयं यथा सागर गच्छति सागरं सर्वदेव नमस्कारः केशवं प्रति गच्छति। अर्थः तु जानीमः। क्रियापदं किम् अत्र? गच्छति चलयो, गच्छति। इतोपि एकं क्रियापदमस्ति। गच्छति इतोपि एकं क्रियापदमस्ति। प्रति तत्र प्रति क्रियापदं नास्ति, केवलं गच्छति एव। तत्र तो नमस्कारः पतितमिति अस्ति, परन्तु क्रियापदं नास्ति। क्रियापदस्य अर्थं ददाति। गच्छति, किं गच्छति? किं गच्छति? तोयं गच्छति। तोयं गच्छति। तोयं तोयं गच्छति। किं तोयं गच्छति? आकाशात् पतितं तोयं न पतितं तोयं। किं तोयं? किं जलं? पतितं तोयं। कुतः पतितं? कुतः पतितं तोयं? आकाशात् पतितं तोयं आकाशात् पतितं तोयं कुत्र गच्छति? सागरं गच्छति इति प्रथमं वाक्यं। आकाशात् पतितं तोयं सागरं गच्छति। तत्र वयं जानीमः, गंगा नदी प्रवहति, गंगासागरे विलीना भवति सा नदी। अस्तु वा? कावेरी सा अपि तथैव, तस्याः अपि गतिः तथैव भवति। यथा यथा आकाशात् पतितं तोयं सागरं गच्छति तथा, तथा इति तत्र नास्ति, वयं तत्र योजयामः। तथा सर्वदेव नमस्कारः इत्युक्ते किम्? ये नमस्काराः अन्ये देवाः सन्ति, तेषां कृते यदा वयं नमस्कारान् कुर्मः, ते सर्वे नमस्काराः यः कोऽपि देवः भवतु, गणेशः भवतु, पार्वती भवतु, शिवः भवतु, इन्द्रः भवतु, यः कोऽपि भवतु, सः नमस्कार, सर्वे नमस्काराः कुत्र संस्कारः कुत्र गच्छति? गच्छति, प्रति गच्छति, प्रति गच्छति। कं प्रति गच्छति? केशवं प्रति गच्छति। अर्थः अवगतम्? सामान्य अर्थः। अत्र इतोपि एकः गूढार्थः अस्ति। सः अर्थः कः? सामान्य अर्थः एवं, यः कोऽपि एतद् भवतु गच्छति इति। सरयु, पतति। पतति, किं पतति? तोयं पतति। तोयं पतति। तोयं कुतः पतति? तोयं सागरे पतति। कुतः पतति? कुतः पतति? आकाशात् तोयं पतति। आकाशात् तोयं पतति। तोयं नाम जलं। पतति, जलं पतति। जलं कुतः पतति? जलं आकाशात् पतितं तोयं प्रथमं तु पतति। किं पतति? तोयं पतति। तोयं कुतः पतति? तोयं आकाशात् पतति। तावदेव। गच्छति तद् भिन्नं, सागरं गच्छति। सो पतितम् इति अस्ति किल, तत्र वयं क्रियापदं योजयामः, पतति इति। कुतः इति प्रायः न अंडर्स्टूड। कुतः फ्रॉम वेयर वयं पठितवन्तः कुतः इति। पठितवन्तः। गोविन्दः आगच्छति, गोविन्दः भारतम् आगच्छति, अथवा गोविन्दः हर्षस्य गृहम् आगच्छति। गोविन्दः हर्षस्य गृहं कुतः आगच्छति? ट्रेसीतः आगच्छति। अथवा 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 गोविन्दः सिंहस्य गृहतः श्रीवत्सस्य गृहं गच्छति। गोविन्दः कुतः श्रीवत्सस्य गृहं गच्छति? श्रीहर्षस्य गृहतः गच्छति। गृहतः गृहात्।
गृहात् आकाशतः आकाशात् समानम् अस्तु तर्हि सरयु suppose you have a problem issue, for example, sometimes what do we think when there is a problem? We want to solve it, but the problem is so much. What do we think? It will tension. Tension. ನಿಮ್ಮ ಅಜ್ಜಿ ಏನ್ ಹೇಳ್ತಾರೆ ನಿಂಗೆ ತಲೆ ಮೇಲೆ ಏನೋ ಬಿದ್ದಂಗೆ ಆಡ್ತೀಯಲ್ಲೋ ಅಂತ ಅಂದ್ಬಿಟ್ಟು ರೈಟ್ ಸೊ ಶ್ಲೋಕೆ किमस्ति आकाशात् किं पतति सरयु तोयं जलं पतति आकाशात् तोयं पतति जलं पतति आकाशात् आकाशः पतति वा will from sky will fall sky will never fall केवलं जलमेव पतति ततः तद इत्युक्ते आङ्ग्लभाषया वयं वदामः we act as if sky has fallen परन्तु एषः rain is from not sky will not fall एषः श्लोकः किं वदति आकाशात् आकाशः कदापि न पतति केवलं जलं पतति इत्युक्ते यत्किमपि भवतु जीवने टेन्शन न आवश्यकम् अस्तु वा आकाशः कदापि न पतति वयं किं कुर्मः ओ आकाशः एव पतति इत्युक्ते सर्वं गतं किमपि न शक्यम् इदानीम् अभवत् इति वयम् एवं तिष्ठामः तथा मा तिष्ठन्तु इति वक्तुम् एषः श्लोकः आकाशात् किं पतति जलं पतति आकाशात् आकाशः न पतति अवगतम् सामान्य अर्थः तद् आकाशात् पतितं तोयं सागरं यथा सागरं गच्छति परन्तु सर्वनमस्कारः इत्यादिकं तद् तथा तदपि आवश्यकं तथापि चिन्तयामः परन्तु अत्र प्रथमपादः यदस्ति आकाशात् पतितं तोयम् इति actually it's a loaded philosophical statement asti about soul avagachanti va about soul and supreme soul no soul bhinnam tatra kim vadami itukte vayam jeevane अनेकान् क्लेशान् तत्र अनुभवामः सो क्लेशाः तु आगच्छन्ति गच्छन्ति जीवनस्य एण्ड् न भवति इति अहं कुत्रचित् पठितवान् एतद् श्लोकस्य पूर्वार्धमिति पूर्वार्धं शङ्करः आदिशङ्करः लिखितवान् द्वितीय उत्तरार्धं सत्यं तदस्ति तद् वैचारिकं तद् अस्ति वेदान्तं सामान्यजीवने किं ಚಿಂತನೀಯಂ ಇತಿ ಅಂದ್ರೆ ಅದು ಗ್ರಾಮ್ಯಾಟಿಕಲಿ ಬರೀ ಫಸ್ಟ್ ಸೆಂಟೆನ್ಸ್ ಮಾತ್ರ ಇರಕ್ಕಾಗಲ್ಲಲ್ವಾ ಹೇಗೆ ಸಾಗರಕ್ಕೆ ಹೋಗುತ್ತೆ ಅಂತ ನಿಲ್ಲಿಸ್ಬಿಟ್ರೆ ಅದಕ್ಕೆ ಮೀನಿಂಗ್ ಇರಲ್ಲ सत्यं तदस्ति अहं केवलम् अस्माकं जीवने क्लेशाः भवन्ति तदा एंड ऑफ द वर्ल्ड इति आङ्ग्लभाषायां वदामः किल दट्स् व्हाट आई एम सेइंग उपमान एंड ऑफ द वर्ल्ड इति उपमान ಸೇರ್ಲೇಬೇಕಲ್ಲ उपमान तदस्ति न तदो श्लोके अस्ति तस्मिन् विषये अहं न किमपि न वदामि श्लोकः तथा अस्ति केवलं प्रथमपादं स्वीकुर्मश्चेत् आकाशात् पतितं त्वमित्येव स्वीकुर्मः तस्य सामान्य अर्थः आकाशात् जलं पतति आकाशात् आकाशः कदापि न पतति कोऽपि क्लेशः भवतु एंड ऑफ द वर्ल्ड नास्ति इति एंड ऑफ द वर्ल्ड नास्ति अस्तु वा अस्तु तर्हि अत्र वयं विरमामः मङ्गलश्लोकं सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु कश्चित् दुःखभाग् भवेत् ओम शान्ति शान्ति शान्तिः अहम् उक्तवान् किल अत्र पोर्ट्लैन् मध्ये अस्मि इति अत्र जनद्वयस्य परिचयं कारयामि चिन्ता अस्ति चिन्ता मम कुटुम्बः सो एषः श्रीमन्तः इति महोदय PhD किल पर्ड्यू यूनिवर्सिटी इंडियाना मध्ये मेकानिकल इंजीनियरिंग मध्ये PhD प्राप्तवान् अत्र पोर्ट्लैंड मध्ये तु
इंटेल् कार्यालयः अस्ति तत्र सिलिकान् तत्र कार्यं करोति स्म तादृशमेव अन्यः कार्यालयः तत्र महोदयः तदेव सेमिकण्डक्टर्स् इत्यादि विषयेषु करोति संस्कृतं पठति पाठयति इत्यादिकम् अस्माकं कार्यकर्ता पोर्ट्लैण्ड् मध्ये श्रीमन्तः इति मूलतः आन्ध्रप्रदेशतः अनन्तरम् अत्र सत्यसाई बाबा तत्र तेषां गणः अपि अस्ति महोदयः तत्रापि सक्रियः अस्ति अनन्तरम् अत्र भगिनी इदानीं मम कृते चायम् इत्यादिकं सिद्धतां कुर्वती अस्ति मम गन्तव्यं शान्ता भगिनी इति एषा अपि PhD कृतवती अस्ति UCLA मध्ये कस्मिन् विषये भगिनी कंप्यूटर् सैन्स् मध्ये आप्टिक्स् तत्र आप्टिक्स् विषये एषा इदानीम् इंटेल् मध्ये कार्यं करोति अनन्तरम् एतयोः एका पुत्री वर्तते सा तु निद्रां कुर्वती अस्ति सती इति नाम एते मम बान्धवाः मम अग्रजायाः भारते एकः पुत्रः अपरः पुत्रः सा स्नुषा अनन्तरं तयोः पुत्री चतुर्थे वर्गे पठति सा सरयूः इति नाम इदानीं पञ्चमवर्गं गच्छति तत्र सरयू इति वा ओ अत्रापि सरयू इति काचित् अस्ति इति वदन्ति ते अस्तु एवं मम यदा प्रवासार्थं गच्छामि एवं संस्कृतकार्यकर्तॄणां गृहेषु मम वासः एते सर्वे सम्यक् मां पालयन्ति इदानीं भगिनी मम कृते चायम् इत्यादिकं सज्जीकुर्वती अस्ति अस्तु मिलामः शुभरात्रिः शुभरात्रिः नमस्ते एकक्षणम् एकं फोटो स्वीकुर्मः तत्र अस्तु फोटो स्वीकुर्मः वा अस्तु सम्यक् अस्तु मिलामः